इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। निर्वाचनायोगेन अद्य बिहार विधानसभा निर्वाचनेभ्यः प्राक् अन्तिमा मतदाता सूचिः प्रकाशिता। भारतेन गाजा संघर्ष समाप्तेः अमेरिकायाः योजनायाः स्वागतं कृतम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अयं शान्त्यै व्यवहार्यः मार्गः प्रोक्तः। रक्षामन्त्री राजनाथसिंहः अवोचत् सिन्दूराभियानावधौ भारतीय सशस्त्रबलानां परस्पर सञ्चालन क्षमतया ऐक्यभावनया च महत्वपूर्णा भूमिका निभालिता। देशे अद्य दुर्गा अष्टमी पर्व महतोल्लासेन आचर्यते। अपि च गुवाहाट्यां महिलानाम् एकदिवसीय विश्वचषक क्रिकेट स्पर्धायाम् अद्य प्रथमा स्पर्धा भारत श्रीलंका दलयोः मध्ये अनुवर्तते। अथ वार्ताः विस्तरेण। निर्वाचनायोगेन बिहारे विशेष गहन पुनरीक्षणस्य अनन्तरम् अद्य अन्तिमा मतदाता सूचिः प्रकाशिता। इयं निर्वाचनायोगस्य आधिकारिके वेबसाइट इति अन्तर्जालपटले उपलब्धा अस्ति। बिहारस्य मुख्य निर्वाचनाधिकारी कार्यालयस्य अनुसारं मतदाता सूचेः प्रतयः समेभ्यः जनपद निर्वाचनाधिकारिभ्यः सह जनपदाधिकारिभ्यः च प्रदास्यन्ते। भारतेन गाजा संघर्षं समापयितुम् एकस्याः व्यापकयोजनायाः अमेरिकीय राष्ट्रपतेः डोनाल्ड ट्रम्पस्य घोषणायाः स्वागतं कृतम्। सामाजिक सञ्चारपटले प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् इयं योजना फलिस्तीन इस्राएल देशयोः नागरिकैः सह पश्चिम एशिया क्षेत्राय च दीर्घकालिक स्थायि शान्ति सुरक्षा विकासानां व्यवहार्य मार्गं प्रदास्यति। प्रधानमन्त्रिणा आशा प्रकटिता यत् समेऽपि सम्बद्धपक्षाः राष्ट्रपतेः ट्रम्पस्य पदक्षेपाय ऐकमत्यं भविष्यन्ति। अमुं संघर्षं समापयितुं शान्तिं सुनिश्चेतुम् अस्य प्रयासस्य समर्थनं च करिष्यन्ति। भारते इस्राएलदेशस्य राजदूतेन रुवेन अजार इत्यनेन गाजा इत्यत्र संघर्षं समापनोद्देश्येन अमेरिकायाः नेतृत्वयुतायाः शान्तियोजनायाः समर्थनाय प्रधानमन्त्रिणः नरेन्द्रमोदिनः आभारः प्रकटितः। अद्य नवदिल्ल्यां संवाददातृ सम्मेलने श्रीमता अजारेण अयं घटनाक्रमः ऐतिह्यं प्रोक्तम्। रक्षामन्त्री राजनाथसिंहः अवोचत् यत् भारतीय सशस्त्रबलानां मध्ये परस्परं सञ्चालनक्षमताय ऐक्यं च वर्तमानसमये सफल सञ्चालनस्य आवश्यकता जायेते। राजधान्यां नवदिल्ल्याम् अद्य सैन्यत्रयस्य संगोष्ठीं सम्बोधयन् श्रीसिंहः एतत् अवोचत्। तेनोक्तं यत् एकविंशां शताब्द्याम् अपायाः संवर्धिताः। श्रीसिंहेनोक्तं यत् भूमिः, समुद्रः, वायुः, अन्तरिक्षः, साइबर स्पेस इत्येते परस्परं गहनतया सम्पृक्ताः। रक्षामन्त्री अवदत् यत् ऑपरेशन सिन्दूर इति अभियानस्य अवधौ भारतेन स्वीय वायु रक्षा ऐक्ये बृहत्तरं प्रदर्शनं कृतम्, यत् निर्णायकं सञ्जातम्, यतो हि भारतीय सेना जगतः सर्वोत्तमा सेना वर्तते। हमारी सेनाओं ने ऑपरेशन सिंदूर को अंजाम दिया है। इसके लिए मैं आप सबको और तीनों सर्विसेज के अपने सेना के अधिकारियों और जवानों को मैं बधाई देता हूं। और यह ऑपरेशन इस बात का प्रमाण है, जब हमारी सेनाएं आपस में मिलकर काम करती हैं तो उनकी कंबाइंड स्ट्रेंथ कितनी बढ़ जाती है, यानी बड़ी से बड़ी चुनौती का भी मुकाबला करने में वह सक्षम हो जाती हैं और उस चुनौती पर विजय प्राप्त करती हैं। रक्षामन्त्री एकीकृत सञ्चालनस्य अस्मिन् युगे निरीक्षण लेखा परीक्षा प्रणाल्योः परस्परं निर्बाधरूपेण संयोजने बलं प्रदत्तम्। अपि च उक्तं यत् साइबर सूचनायुद्धस्य मानकानाम् ऐक्यस्य आवश्यकता वर्तते। रक्षाप्रमुखः जनरल अनिल चौहानः भविष्ये परमाणवास्त्रैः उत्पत्स्यमानान् जैविक अपायान् अथ रेडियोधर्मी पदार्थैः, रेडियोतरङ्गैः च जायमाने प्रदूषणे नियन्त्रणाय रक्षासन्नद्धतानाम् आह्वानं कृतम्।
अद्य राजधान्यां नवदिल्ल्यां सैन्यचिकित्सासेवायाः 100तमे स्थापना दिवसे आयोजितं वैज्ञानिकसत्रं सम्बोधयता तेनोक्तं यत् कोविड महामार्याः अनन्तरं जैविकानाम् अपायानां सम्भावना समेधिता। जनरल चौहानेन परमाणु अपायान् विरुध्य भारत निर्भय भारताय प्रधानमन्त्रिणः नरेन्द्रमोदिनः आह्वानमपि स्मारितम्। यूरोपीय मध्यपूर्व भागस्य नेतारः गाजा कृते अमेरिकायाः नवीन शान्ति योजनायाः स्वागतम् अकुर्वन्। योजनायां सैन्य अभियानानां तत्काल समापनस्य प्रस्तावो वर्तते। अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्पः हमासं प्रति अवदत् यत् इयं योजना स्वीकरणीया। संयुक्त अरब अमीरातः, सऊदी अरब, कतर, मिस्र, जॉर्डन, तुर्की, इंडोनेशिया, पाकिस्तानस्य च विदेशमन्त्रिणः एकस्मिन् संयुक्त वक्तव्ये युद्धसमापनस्य ट्रम्पवर्यस्य प्रयासानां प्रशंसाम् अकुर्वन्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in इति वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। केन्द्रीय मन्त्री राजीव रंजन सिंहः अवोचत् यत् भारतेन खाद्य सुरक्षां सुनिश्चेतुं पोषण सम्बद्ध परिणामेषु परिष्काराय, आजीविका सुदृढीकरणाय, निर्धनतोन्मूलनाय च परिवर्तनकारी समावेशी पदक्षेपो विहितः। रोम इत्यत्र खाद्य कृषि संगठनस्य द्वितीये वैश्विक सम्मेलने तेन भारतस्य कृषक सम्बद्धेषु नवाचार परिवर्तनेषु प्रोक्तं यत् देशे पशुधन दुग्धोत्पाद क्षेत्रं समावेशी विकासाय गतिं ददाति। नवरात्र पर्वणः अष्टमे दिने अद्य महाष्टम्यां देव्याः दुर्गायाः महागौरी स्वरूपस्य पूजा सर्वत्र विधीयते। अत्रावसरे राष्ट्रपतिः द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी, केन्द्रीय गृहमन्त्री अमित शाह च देशविदेशेषु भारतीय नागरिकेभ्यः दुर्गापूजायाः शुभकामनाः दत्तवन्तः। वियतनामदेशे बुआलोई चक्रवातेन मृतकानां संख्या 26 अभवत्। अस्मिन् चक्रवाते 85 गृहाणि प्रध्वंसितानि। वियतनामदेशस्य प्रधानमन्त्री स्थानीय प्रशासनं निर्दिष्टवान् यत् आवश्यक सुरक्षाकार्याणि कुर्यात्। तेन शैक्षणिक संस्थानां, चिकित्सा सौविध्यानां च पुनः सञ्चालनाय निर्दिष्टं प्रदत्तम्। अमुना शोकसन्तप्त जनानां प्रति संवेदनाः अपि प्रकटिताः। पाकिस्तानस्य क्वेटा नगरे दुरापादिते विस्फोटे 10 जनाः मृताः। अयं विस्फोटः पाकिस्तानस्य अर्धसैन्यबलस्य मुख्यालयस्य बहिः अभवत्। सैन्यबलेन प्रोक्तं यत् प्रत्युत्तरे एकः आत्मघाती, अन्ये च 6 आतंकवादिनः व्यापादिताः। महिलानाम् एकदिवसीय विश्वचषक क्रिकेट स्पर्धायाम् अद्य प्रथमा स्पर्धा भारत श्रीलंका दलयोः मध्ये अनुवर्तते। श्रीलंकादलेन पणकं विजित्य कन्दुकक्षेपणं स्वीकृतम्। प्रथमा क्रीडा गौहाट्यां प्रचलति। भारतीयदलेन अन्तिमवार्तालेखनसमयं यावत् 28 क्षेपचक्रेषु 6 क्रीडिकाणां हानौ 25 धावनाङ्काः निर्मिताः। अन्ते मुख्यवार्ताः पुनरेकवारं श्रूयन्ताम्। निर्वाचनायोगेन अद्य बिहार विधानसभा निर्वाचनेभ्यः प्राक् अन्तिमा मतदाता सूचिः प्रकाशिता। भारतेन गाजा संघर्ष समाप्तेः अमेरिकायाः योजनायाः स्वागतं कृतम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अयं शान्त्यै व्यवहार्यः मार्गः प्रोक्तः। रक्षामन्त्री राजनाथ सिंहः अवोचत् यत् सिन्दूराभियानावधौ भारतीय सशस्त्रबलानां परस्पर सञ्चालन क्षमतया, ऐक्यभावनया च महत्वपूर्णा भूमिका निभालिता। देशे अद्य दुर्गा अष्टमी पर्व महतोल्लासेन परिपाल्यते।
अपि च गुवाहाट्यां महिलानाम् एकदिवसीय विश्वचषक क्रिकेट स्पर्धायाम् अद्य प्रथमा स्पर्धा भारत श्रीलंका दलयोः मध्ये अनुवर्तते। इति वार्ताः।